राम रामाय जनकदत्तवाक्यपालकाय दशरथ नन्दनाय रम्य स्वागतम्। राम रामाय जनकदत्तवाक्यपालकाय दशरथ नन्दनाय रम्य स्वागतम्। रामभद्राय वरद मातृप्रेमदुग्धपाय कोसलेशजासुताय कुम्भ स्वागतम्। रामभद्राय वरद मातृप्रेमदुग्धपाय कोसलेशजासुताय कुम्भ स्वागतम्। रामचन्द्राय त्यक्तरागभोगवनगताय चारुकेकयीसुताय भूरि स्वागतम्। रामचन्द्राय त्यक्तरागभोगवनगताय चारुकेकयीसुताय भूरि स्वागतम्। वेदसे सकलवेदवेदान्तवेद्याय पुरुषोत्तमाय ते महित स्वागतम्। वेदसे सकलवेदवेदान्तवेद्याय पुरुषोत्तमाय ते महित स्वागतम्। रघुनाथाय प्रजापालकाय पुण्यदाय मोक्षदायोद्यगाय दिव्य स्वागतम्। रघुनाथाय प्रजापालकाय पुण्यदाय मोक्षदायोद्यगाय दिव्य स्वागतम्। नाथाय एकपत्नीभर्तृकाय सुन्दराय जानकी वल्लभाय भव्य स्वागतम्। नाथाय एकपत्नीभर्तृकाय सुन्दराय जानकी वल्लभाय भव्य स्वागतम्। हनुमदर्चिताङ्घ्रिकाय वानरसैन्यकाय प्रेमसेतुबन्धकाय प्रेम स्वागतम्। हनुमदर्चिताङ्घ्रिकाय वानरसैन्यकाय प्रेमसेतुबन्धकाय प्रेम स्वागतम्। लक्ष्मणाग्रजाय कुम्भकर्णाग्रजध्वंसकाय भरतसेव्यपादुकाय भक्ति स्वागतम्। लक्ष्मणाग्रजाय कुम्भकर्णाग्रजध्वंसकाय भरतसेव्यपादुकाय भक्ति स्वागतम्। आत्मगुर्वर्पित खड्गयुक्तकरवराय साक्षिशार्पिताष्टकाय सर्वस्वार्पणम्। आत्मगुर्वर्पित खड्गयुक्तकरवराय साक्षिशार्पिताष्टकाय सर्वस्वार्पणम्। साक्षिशार्पिताष्टकाय सर्वस्वार्पणम्। साक्षिशार्पिताष्टकाय सर्वस्वार्पणम्। साक्षिशार्पिताष्टकाय।